आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति। त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति। अहं तव पादयो कोटि नमामि। आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति। त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति। अहं तव पादयो कोटि नमामि। आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति। त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति। अहं तव पादयो कोटि नमामि। आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति। त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति। अहं तव पादयो कोटि नमामि। आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति। त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति। अहं तव पादयो कोटि नमामि। आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति। त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति। अहं तव पादयो कोटि नमामि। आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति। त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति। अहं तव पादयो कोटि नमामि। आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति। त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति। अहं तव पादयो कोटि नमामि। आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति। त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति। अहं तव पादयो कोटि नमामि। आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति। त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति। अहं तव पादयो कोटि नमामि। आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति। त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति। अहं तव पादयो कोटि नमामि। आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति। त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति। अहं तव पादयो कोटि नमामि। आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति। त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति। अहं तव पादयो कोटि नमामि। आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति। त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति। अहं तव पादयो कोटि नमामि। आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति। त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति। अहं तव पादयो कोटि नमामि। आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति। त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति। अहं तव पादयो कोटि नमामि। आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति। त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति। अहं तव पादयो कोटि नमामि। आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति। त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति। अहं तव पादयो कोटि नमामि। आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति। त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति। अहं तव पादयो कोटि नमामि। आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति।
त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि। आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि। आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि। आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि। आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि। आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि। आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि। आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि। आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि। आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि। आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि। आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि। आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि। आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि। आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि। आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि। आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि। आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि। आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि। आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि।
आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति
त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि
आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति
त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि आदित्यदेव त्वमेव सर्वेषां जनानां प्रकाशम् ऊर्जां च प्रददाति त्वमेव सर्वेषां शरीरं स्वस्थ्यं रक्षति अहं तव पादयोः कोटि नमामि